इन्द्रो वस्सवः साध्याः शिन्वो मरुतो मनुः वायुर्वहिन्य प्रजा प्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याखगपूषा गवस्तिवान् सुवर्णसदृशो भानुर्हिरण्यवेत्ता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिमरीचिमान् तिमिरोऽन्यमन्थः शम्भुसत्त्वष्टामार्तण्ड अंशुमान् हिरण्यगर्वा शिशिरस्तपनो भास्करो रविः अग्निगर्भोदित्यः पुत्रः शङ्खशिशिरनाशनः व्योमनाथ स्तमो भेदी ऋग्यजुषामपारगः घनावृष्टिरणं मित्रो विन्ध्यवीथिपलम्बम् आतपी मण्डली मृत्युः पिङ्गलशर्वतापनः कविभिर्वशो महातेजा रक्ताशरबभवोदवः नक्षत्रग्रहताराणमाधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्यमस्तु तम् नमः पूर्वागिरये पश्चिमाये नमो नमः ज्योतिर्गणानां पतये दिधिपतये नमः जयाय जगभद्राय हरश्ववाहु नमो नमः नमो नमः सहस्रसावो आदित्याय नमो नमः।